प्रधानमंत्री नरेंद्र मोदी हिमाचल प्रदेशस्य धर्मशालायां नीति आयोग द्वारा आयोजितस्य अखिल भारतीय मुख्य सचिवानां सम्मेलनस्य अध्यक्षताम् अकरोत्। जनपदान् भारतस्य प्रेरणादायकान् जनपदान् कर्तुं प्रयासः करणीयः इति सविशेषं प्रावोचत् मोदी। केंद्र सर्वकारेण अग्निपथ नियुक्ति योजनायाः कृते अधिकतम आयुसीमा 21 वर्षतः संवर्ध्य 23 वर्षमिता कृता अस्ति। रक्षामन्त्रालयः उक्तवान् यत् आयुसीमा कृते लाभः केवलम् ऐषमः प्रस्तावितनियुक्तौ एकवारमेव प्रदास्यते। रक्षामंत्री राजनाथ सिंहः जम्मूकश्मीरस्य द्विदिवसीय यात्रायां वर्तते। अद्य अस्य यात्रायाः द्वितीयः दिवसः अस्ति। अद्य रक्षामंत्री राजनाथ सिंहः प्रधानमंत्री नरेंद्र मोदी अद्य आरभ्य गुजरातस्य द्विदिवसीय यात्रायां गमिष्यति। प्रधानमंत्री 21 सहस्र कोटि रूप्यकाणां विकासपरियोजनानामपि लोकार्पणं शिलान्यासं च करिष्यति। रक्षामंत्री राजनाथ सिंह जम्मूकश्मीरस्य द्विदिवसीय यात्रायां वर्तते। अद्य अस्य यात्रायाः द्वितीयः दिवसः अस्ति। अद्य रक्षामंत्री राजनाथ सिंह जम्वां समायोक्ष्यमाणस्य महाराज गुलाब सिंह वर्यस्य राज्याभिषेक समारोहस्य 200तमे वर्षपूर्ति कार्यक्रमे सहभागं करिष्यति। भारतस्य आतिथ्य अनुष्ठाने समायोजितम् आसियान देशानां विदेश मन्त्रिणाम् उपवेशनम् अद्य नवदिल्ल्यां सम्पन्नमेति। आसियान भारत वार्ता सम्बद्धानां 300तम वर्षग्रन्थस्य उपलक्ष्ये उपवेशनस्य कृतम् आसीत् आयोजनम्। भारत दक्षिण अफ्रीकयोः मध्ये क्रीड्यमानायाः 25-20 स्पर्धाशृङ्खलायाः चतुर्थं द्वन्द्वम् अद्य सायं राजकोट क्रीडाङ्गणे क्रीडिष्यते। अफ्रीकीयदलेन स्पर्धाशृङ्खलायाम् अङ्कद्वयस्य अग्रता अधिगता अस्ति। अभिवादये, अहमस्मि हेमलता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेंद्र मोदी हिमाचल प्रदेशस्य धर्मशालायां नीति आयोग द्वारा आयोजितस्य अखिल भारतीय मुख्य सचिवानां सम्मेलनस्य अध्यक्षताम् अकरोत्। आकांक्षी जनपद कार्यक्रमस्य सफलतायाः समर्थनं कुर्वता प्रधानमन्त्रिणा कथितं यत् प्रशासनेन एतान् जनपदान् भारतस्य प्रेरणादायकान् जनपदान् कर्तुं प्रयासः करणीयः। अपि च कार्यक्रमस्य नगरप्रखण्डतः नगरपर्यन्तं विस्तारः करणीयः। तेन अग्रे कथितं यत् भारतस्य युवाधिकारिणः तेषां नूतनविचारैः परिवर्तनम् आनयितुम् आकांक्षी जनपदेषु सज्जाः भवेयुः। तेन अग्रे कथितं यत् प्रविधि प्रौद्योगिक्याः लाभं स्वीकृत्य मोबाइल ऐप इत्यस्य माध्यमेन प्रशिक्षणं दृढं कर्तुं शक्यते। इतः पूर्वं प्रधानमन्त्रिणः आगमने राज्यपालः राजेन्द्र विश्वनाथ आर्लेकरः मुख्यमंत्री जयराम ठाकुरः च तस्य स्वागतं कृतवन्तौ। सम्मेलने भागग्रहणपूर्वं प्रधानमंत्री धर्मशालायां पथप्रदर्शनम् अकरोत्। अस्मिन् क्रमे प्रधानमंत्री हस्तम् उत्थाप्य जनानाम् अभिवादनम् अकरोत्। तत्रैव स्वकीय प्रियनेतुः दर्शनं कर्तुं मार्गे धर्मशालायाः जनानां सम्मर्दः दर्शनीयः आसीत्। केंद्र सर्वकारेण अग्निपथ नियुक्ति योजनायाः कृते अधिकतम आयुसीमा 21 वर्षतः संवर्ध्य 23 वर्षमिता कृता अस्ति। रक्षामन्त्रालयः उक्तवान् यत् आयुसीमा कृते लाभः केवलम् ऐषमः प्रस्तावितनियुक्तौ एकवारमेव प्रदास्यते। विगतवर्षद्वये नियुक्तेः अभावकारणेन एषः निर्णयः स्वीकृतः अस्ति। केन्द्रीय मन्त्रिमण्डलेन मंगलवासरे अग्निपथ नियुक्ति योजना अनुमोदिता आसीत्। एतस्याः अन्तर्गतं भारतीय युवकाः 4 वर्षपर्यन्तं सशस्त्रबलानां नियमित भटत्वेन राष्ट्रसेवायै अवसरं प्राप्स्यन्ति। ध्यानास्पदमस्ति यत् एतस्याः योजनायाः अन्तर्गतं प्राचिताः युवकाः अग्निवीराः इति नाम्ना आकारयिष्यन्ते। सैन्यबलत्रयस्य मानवसंसाधननीतौ नवयुगस्य प्रवर्तनार्थं सर्वकारेण एषः रक्षानीति परिष्कारः कृतः अस्ति।
प्रधानमंत्री नरेंद्र मोदी अद्य आरभ्य गुजरातस्य द्विदिवसीय यात्रायां गमिष्यति। श्रीमोदी शनिवासरे पावागढ़ इत्याख्ये पर्वते संस्थितस्य श्रीकालिका मातुः पुनर्विकसितस्य मन्दिरस्य शुभारम्भं करिष्यति। प्रधानमंत्री 21 सहस्रकोटि रूप्यकाणां विकास परियोजनानामपि लोकार्पणं शिलान्यासं च करिष्यति। श्रीमोदी वडोदरा मध्ये गुजरात गौरवाभियाने अपि सम्मिलितः भविष्यति। प्रधानमंत्री रेल विभागस्य 16 सहस्रकोटि रूप्यकतः अपि अधिकमूल्यानां विभिन्न परियोजनानां लोकार्पणं शिलान्यासं च करिष्यति। प्रधानमंत्री गुजरातस्य दाभोई तालुकायाः कुण्ढेला नामके ग्रामे गुजरात केन्द्रीय विश्वविद्यालयस्य आधारशिलामपि स्थापयिष्यति। एषः मुख्यमंत्री मातृशक्ति योजनायाः शुभारम्भम् अपि करिष्यति, यद्धि मातृत्वे बाल स्वास्थ्य परिष्कारे च केन्द्रिता अस्ति। रक्षामंत्री राजनाथ सिंह जम्मू कश्मीरस्य द्विदिवसीय यात्रायां वर्तते। अद्य अस्य यात्रायाः द्वितीयः दिवसः अस्ति। अद्य रक्षामंत्री राजनाथ सिंह जम्वां समायोक्ष्यमाणस्य महाराजा गुलाब सिंह वर्यस्य राज्याभिषेक समारोहस्य 200तमे वर्षपूर्ति कार्यक्रमे सहभागं करिष्यति। इतः पूर्वं ह्यः रक्षामंत्री बारामूला कैंट मध्ये यात्रायाः तत्रत्य सीमाग्रवर्ती सुरक्षा बल स्थात्रेषु गत्वा तत्रत्यान् राष्ट्ररक्षापरान् भटान् मिलितवान् आसीत्। तेषाम् उत्साहवर्धनम् अपि कृतवान् आसीत्। राजनाथ सिंह सैन्य बलस्य रक्षा सज्जतानाम् अपि समीक्षां कृतवान्। सहैव अधिकारिभिः साकं नियन्त्रण रेखायाः सुरक्षा स्थितिम् अपि समीक्षितवान्। एतस्मिन् अवसरे राजनाथ सिंह उक्तवान् यत् प्राणपरेण अपि मातृभूमेः रक्षायाः कृते तत्परता अस्माकं सैन्यवीरेषु वर्तते। आतंकवादी वारदातें भी पहले बड़ी संख्या में होती थी, लेकिन अब वह नाम मात्र रह गई हैं। उसका श्रेय भी यदि किसी को जाता है तो हमारे सेना के जवानों को जाता है, हमारे सीआरपीएफ बॉर्डर सिक्योरिटी फोर्स के जवानों को और जम्मू कश्मीर पुलिस के जवानों को जाता है। पाकिस्तान बराबर ब्लीड इंडिया विद थाउजेंड्स ऑफ कट्स के साथ हर समय यह कोशिश करता है कि भारत सदैव परेशान रहे, लेकिन आप सब इस देश की ऐसी फेंसिंग वायर हैं कि जिसके कट का प्रयास करने वाले खुद ही ब्रीडिंग के शिकार हो जाते हैं और आपकी मुस्तैदी से उसके अपने कट के प्रयास का खुद ही खामियाजा हमारे पड़ोसी को भुगतना पड़ता है। राजनाथ सिंहेन उक्तं यत् भारतं निखिलमपि विश्वं वसुधैव कुटुम्बकम् इति भावनया परिवारदृशा च परिपश्यति। जिस देश की धरती से यहाँ के संत महात्माओं ने भारत की सीमा में रहने वाले लोगों को ही अपने परिवार का सदस्य नहीं माना है, बल्कि पूरे विश्व की धरा पर रहने वाले लोगों को अपने परिवार का सदस्य मानते हुए वसुधैव कुटुंबकम, द होल वर्ल्ड इज ए फैमिली, यह मैसेज सारी दुनिया को किसी देश की धरती से गया है तो केवल और केवल हमारे और आपके देश की धरती या भारत से गया है। स्वदेशो लोकत्रयम, यह हमारे देश के ऋषि और मनीषियों ने कहा है, यानी केवल धरती ही नहीं बल्कि तीनों लोग हमारे परिवार हैं। इतना बड़ा मन इन भारतवासियों का है। हमारा चरित्र रहा है, हमने न तो किसी के स्वाभिमान पर कभी चोट पहुंचाने की कोशिश की है और न तो दुनिया के किसी देश की 1 इंच जमीन पर हमने कभी कब्जा करने की कोशिश की है। भारतेन दक्षिण पूर्व एशिया महाद्वीपीय देशानां संघटनस्य आसियान इत्येतस्य विदेश महासचिवानां च विशेषस्य आसियान भारत विदेश मन्त्रिणाम् उपवेशनस्य आयोजनं कृतम्। एतत् उपवेशनम् आसियान देशानां भारतस्य मध्ये परस्पर सम्बन्धानां 30 वर्षपूर्त्यवसरे आयोज्यते स्म। उपवेशनस्य सह अध्यक्षतां विदेशमन्त्री डॉक्टर सुब्रह्मण्यम जयशंकरः, सिंगापुरस्य विदेशमन्त्री विवियन बालकृष्णन च कृतवन्तौ। विदेशमन्त्रालयः उक्तवान् यत् उपवेशनं मित्रतापूर्णे सहयोगमये च वातावरणे सुसम्पन्नम् अभवत्।
एतस्मिन् उपवेशने भारतस्य आसियान देशानां च मध्ये सम्बन्धाः रेखाङ्किताः अभवन्। मन्त्रालयः अवदत् यत् भारतस्य पूर्वीयदेशैः सह सम्बद्धाः नीतयः दृष्टिकोणः च विस्तृत हिन्द प्रशान्त क्षेत्रस्य कृते आसियान संघटनस्य महत्वपूर्णां भूमिकां द्योतयति। उपवेशने डॉक्टर एस जयशंकरः उक्तवान् यत् भूराजनीतिक सहमाह्वानानि विश्व सम्मुखं स्थिताः अनिश्चितताः च निभाल्य सम्प्रति आसियान संघटनस्य भूमिका पूर्वतः अपि अधिक महत्वपूर्णा जाता अस्ति। एषः उक्तवान् यत् संघटनेन एतस्मिन् क्षेत्रे एकं स्थानं कल्पितम् अस्ति। हिन्द प्रशान्त क्षेत्रे कूटनीतिक आर्थिक संरचनानां विकासाय च आधारः अपि प्रदत्तः अस्ति। आसियान संघटनेन डॉक्टर जयशंकरः उक्तवान् यत् आसियान संघटनं सर्वदा क्षेत्रवादस्य बहुपक्षवादस्य वैश्वीकरणस्य च प्रतीकत्वेन उपस्थितम् अस्ति। ASEAN has always stood tall as a beacon of regionalism, multilateralism and globalization. It has successfully carved out a niche for itself in the region and provided the foundation for the evolving strategic and economic architecture in the Indo-Pacific. ASEAN's role today is perhaps more important than ever before, given the geopolitical challenges and uncertainties that the world faces. India fully supports a strong, unified and prosperous ASEAN, one whose centrality in the Indo-Pacific is fully recognized. A better connected India and ASEAN would be well positioned to promote decentralized globalization and resilient and reliable supply chains that is so needed by the international community. प्रवर्तन निदेशालयेन नेशनल हेराल्ड इति अवैध धनाहरण प्रकरणे कांग्रेस सांसदः राहुल गान्धिने 3 दिवसस्य समयं दत्वा अद्य सः परिपृच्छातः मुक्तः कृतः। अधुना ईडी इति प्रवर्तन निदेशालयः राहुल गान्धिना सह सोमवासरे परिपृच्छां करिष्यति। इतः पूर्वं प्रवर्तन निदेशालयः कांग्रेस सांसद राहुल गान्धिनं शुक्रवासरे चतुर्थवारं परिपृच्छायै आदेशः प्रदत्तः आसीत्, यतोहि राहुलः स्वीय मातुः सोनिया गान्धिनः स्वास्थ्यस्य दुस्वास्थ्य कारणात् 3 दिवसस्य समयः याचितः। तं प्रवर्तन निदेशालयेन स्वीकृतः। इतः पूर्वं निरन्तरं 3 दिवसपर्यन्तं परिपृच्छा कृता आसीत्। भारत दक्षिण अफ्रीकयोः मध्ये क्रीड्यमानायाः 25-20 स्पर्धा श्रृङ्खलायाः चतुर्थं द्वन्द्वम् अद्य सायं राजकोट क्रीडाङ्गणे क्रीडिष्यते। अफ्रीकीयदलेन स्पर्धा श्रृङ्खलायाम् अङ्कद्वयस्य अग्रता अधिगता अस्ति। भारतीयदलस्य प्रयत्न आगामी स्पर्धाः विजित्य द्वन्द्वं साम्यं कर्तुं भविष्यति। ध्यानास्पदं तथ्यमिदम् अस्ति यत् प्रथमद्वन्द्वद्वये पराजयस्य अनन्तरं भारतीयेन दलेन अफ्रीकीयदलं तृतीये द्वन्द्वे 48 धावनाङ्कैः पराभूतम्। अनुभवी पावर लिफ्टर फरमान बाशा गुरुवासरे दक्षिण कोरियायाः प्योंगटेक मध्ये आयोज्यमाना ओशिनिया विश्व पैरा पावर लिफ्टिंग ओपन चैंपियनशिप इति भारोत्तोलन स्पर्धायां रजत पदकं विजितवान्। बाशा यस्य अन्तिम पदकं 18-2000 वर्षे इंडोनेशिया देशे एशिया महाद्वीपीय पैरा स्पर्धायाम् अधिगतम् आसीत्। भारतस्य पैरा स्विमर इति क्रीडा शम्स आलमः पुर्तगाले जायमानायां पैरा स्विमिंग चैंपियनशिप इत्येतस्यां तरण क्रीडायां पुरुषाणां 200 मीटर मितं व्यक्तिगत मेडले SM5 इति मध्ये एका नूतना कीर्तिमत्तां स्थापितवान्। शम्स आलमः अस्मिन् प्रतियोगितायां 6ठे स्थाने अस्ति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।